श्रीगणेशाय नमः। श्रीपीताम्बरायै नमः। अथ श्री बगलामुखी शत्रुविनाशक कवचम्। श्रीदेव्युवाच। नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखी। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेऽवतु। बगलामुखी दोर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च। स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षट्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद्ध्रुवम्। अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति। श्रीदेव्युवाच। नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखी। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेऽवतु। बगलामुखी दोर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च। स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षट्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद्ध्रुवम्। अज्ञात्वा कवचं देवी। तस्य मन्त्रो न सिद्ध्यति। श्रीदेव्युवाच। नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्वमधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखी। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेऽवतु। बगलामुखी दोर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षड्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद्ध्रुवम्। अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति। श्रीदेव्युवाच। नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्वमधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखी। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेऽवतु। बगलामुखी दोर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षड्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद्ध्रुवम्। अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति। श्रीदेव्युवाच। नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर। त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखे। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेवतु। बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च। स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षड्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद्ध्रुवम्। अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति। श्रीदेव्युवाच। नमस्ते शम्भवे तुभ्यं नमस्ते शशिशेखर। त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखे। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेवतु। बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च। स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षड्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद्ध्रुवम्। अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति। श्रीदेव्युवाच। नमस्ते शम्भवे तुभ्यं नमस्ते शशिशेखर। त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि। कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखी। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेऽवतु। बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च। स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षट्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद्ध्रुवम्। अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति। श्रीदेव्युवाच। नमस्ते शम्भवे तुभ्यं नमस्ते शशिशेखर। त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखी। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेऽवतु। बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च। स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षट्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद्ध्रुवम्। अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति। श्रीदेव्युवाच। नमस्ते शम्भवे तुभ्यं नमस्ते शशिशेखर। त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि। महामाया प्रभावतः। पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखी। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेऽवतु। बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च। स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं। यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा। यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी। लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षड्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद् ध्रुवम्। अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति। श्रीदेव्युवाच। नमस्ते शम्भवे तुभ्यं नमस्ते शशिशेखर। त्वत्प्रसादाच्छ्रुतं सर्वमधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं। यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि महामाया प्रभावतः। पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखी। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेऽवतु। बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च। स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं। यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा। यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी। लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षड्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद् ध्रुवम्। अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति। श्रीदेव्युवाच। नमस्ते शम्भवे तुभ्यं नमस्ते शशिशेखर। त्वत्प्रसादाच्छ्रुतं सर्वमधूनां कवचं वद। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं। यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेत् क्षणात्। कवचस्य च देवेशि महामाया प्रभावतः। पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखी। धर्मार्थकाममोक्षेषु। विनियोगः प्रकीर्तितः। ओङ्कारो मे शिरः पातु ह्रीङ्कारो वदनेऽवतु। बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु। दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेति सदा मम। जिह्वां कीलय मे मातर्बगला सर्वसदावतु। बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च। स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं। यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत् क्षणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा। यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी। लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षड्कर्मसिद्धिस्तस्याशु मम तुल्यो भवेद्ध्रुवम्। अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति।